सर्वेभ्यः भूयांसि नमांसि। गत सोमवारे भवद्भिः साकं यः समयः अर्थपूर्णतया नीतः तस्मिन् विषये अहं महान्तं सन्तोषम् अन्वभवम्। तत्र केचन प्रश्नाः कृताः आसन्। तन्मध्ये एकः प्रश्नः वर्तते, गर्भिण्याः महाभारतश्रवणेन कः लाभः, कः सत्परिणामः एवं कः दुष्परिणामः इति। गर्भिण्या महाभारतस्य श्रवणं करणीयमिति कुत्र वर्तते इति अहमपि तत्र अपृच्छम्, यतः मया सः भागः न स्मृतः तत्समये। महाभारतस्य उद्योगपर्वणः 36 अध्याये 136 चैप्टर नंबर गीता प्रेस वर्षन् एकः भागः वर्तते। कृष्णद्वारा पाण्डवान् प्रति कुन्ती एकं सन्देशं प्रापयति। कुन्त्याः सन्देशान्तर्गत एव कश्चन अन्यः भागः वर्तते। विदुला इति काचन राजमाता स्वस्य पुत्रं युद्धार्थं राज्यप्राप्त्यर्थं च बोधयति। तस्मिन् भागे उत्तिष्ठ राज्यं प्राप्नुहि, युद्धं कुरु, शत्रून् जयस्व इत्यादिना स्वपुत्रं प्रति सा प्रोत्साहं ददाति। तामेव कथां कुन्ती अपि पाण्डवेभ्यः बोधयति कृष्णद्वारा। तत्र एकः विषयः एवं वर्तते, जयो नामीतिहासोऽयं श्रोतव्यो विजिगीषुणा। महाभारतं तु इतिहासः इति कथ्यते, तस्य जयः इति संक्षिप्तं नाम। विजिगीषुणा, यः जयं प्राप्तुमिच्छति सः इदं शृणुयादेव सावधानमनस्कः। इदं पुंसवनं चैव वीराजननमेव च। इदं पुंसवनं अभीक्ष्णं गर्भिणी श्रुत्वा ध्रुवं वीरं प्रजायते। यदि गर्भिणी स्त्री इमां कथां शृणोति, विदुलोपाख्यानं कुन्ती सन्देशं च, वीरं पुत्रं प्रजायते। इदमेव पुंसवनं नाम संस्कारः। पुंसवन रूप संस्कार द्वारा इदं प्रकरणं कार्यं करोति इति वयम् अनुभवामः। विद्याशूरं तपश्शूरं दानशूरं तपस्विनं ब्राह्म्याश्रया दीप्यमानं साधुवादे च सम्मतम्। एतादृशं पुत्रं गर्भिणी स्त्री प्रजायते इति तत्र फलश्रुतौ वर्तते। एवं च गर्भिणीरपि अवश्यं महाभारतस्य श्रवणं करणीयमेव। तन्मध्ये तस्मिन् दिवसे मया उक्तं, ये विषयाः तत्र तां प्रति बोधनीयाः इति प्रवक्तृभिः जागरूकैः भवितव्यम्। दुःशासनस्य हत्या, भीमद्वारा हत्या इत्यादयः ये भागाः वर्तन्ते, ते भागाः तत्र अतीव सविवरं न बोधनीयाः। किन्तु ये विषयाः गर्भिण्याः मनसः भयानकाः भवेयुः, तेषाम् अल्परूपेणैव बोधनं करणीयम्। अन्येषां विषयाणां सविवरं बोधनीयं करणीयम् इति ऊहितुं शक्यते। यदि कश्चन शृङ्गाररसपूर्णः भागः भवति, तत्र जनसम्मर्दमध्ये तस्य सम्पूर्णं विवरणं न दीयते। एतत्तु सर्वैरपि ज्ञातमेव। यत्तु लिख्यते तत्र सविवरं शृङ्गार इत्यादि सर्वमपि लिख्यते एव, किन्तु बोधनसमये सन्दर्भं दृष्ट्वा जनानां मनोभावं च दृष्ट्वा तत्सर्वं बोध्यते। एवमेव वीररसपूर्णानां भयानकरसपूर्णानामपि भागः वर्णनीयः इति मे मतिः। परन्तु इदं यद् विदुरोपाख्यानं वर्तते, एवं कुन्ती सन्देशः वर्तते, तस्य तु सविवरं वर्णनं कर्तुं शक्यमेव। अपि च गर्भिण्याः मनसि सत्परिणामं च तद्वर्णनं कुर्यादेव इति अयं विषयः वर्तते। तम् अहं भवद्भ्यः इदानीं वर्णयामि। इममेव भागं भवतां या कक्षा वर्तते तां कक्षां प्रति अनुप्रेषयन्तु, फॉर्वर्ड कुर्वन्तु।
आगामि दिवसेषु नियोगस्य विषये एवं वनपर्वणि धर्मराजेन धर्म अधर्म सुख दुःख विषये यः प्रश्नः कृतः तस्य अपि भागान् अहं प्रेषयामि। धन्यवादाः। गत सोमवारदिवसे मया यत् संस्कृते उपन्यासः प्रवचनं तत्र दत्तं तदा मम काचन स्फूर्तिः आगता। तत्कृते यां स्फूर्तिम् अहं प्राप तत्कृते भवद्भ्यः धन्यवादान् समर्पयितुम् अहम् इच्छामि। यः अत्र उपन्यासः दीयते मम प्रदेशे तस्मिन्नपि उपन्यासमध्ये केचन भागाः न वा प्रत्यहं किन्तु सप्ताहे एकवारं द्विवारं वा केचन भागाः संस्कृते वर्णनीयाः इति मम काचन स्फूर्तिः आगता। अस्माकं व्याट्साप् गणमध्ये केचन विद्वांसः वर्तन्ते, केचन विद्यार्थिनः वर्तन्ते। तेऽपि तु इदम् अवगन्तुं शक्नुवन्त्येव। अन्येऽपि केचन ये संस्कृतं न जानन्ति तथा ते अपि कथायाः ओघम् अवगन्तुं शक्नुवन्त्येव। अतः सप्ताहे एकवारं वा द्विवारं वा संस्कृते वर्णनीयमिति मम काचन स्फूर्तिः आगता। या इयं स्फूर्तिः भवतां कारणात् प्राप्ता तदर्थं भवद्भ्यः धन्यवादान् समर्पयामि। नमस्कारः।